आपका हमारी आध्यात्मिक यात्रा में हार्दिक स्वागत है। आप सुन रहे हैं शिव महापुराण, जो सनातन धर्म के ही अनमोल ग्रंथों में से एक है। इस श्रृंखला में हम आपके लिए ही इस दिव्य ग्रंथ के प्रत्येक अध्याय का सास्वर पाठ प्रस्तुत करेंगे। आइए इस ज्ञान और धर्म की ही यात्रा को आरंभ करें। भगवान महादेव की महिमा और उपदेश से ही सजी इस पावन कथा के साथ ही ओम नमः शिवाय। 35वां अध्याय, शिव सहस्त्र नाम श्लोक। सूत जी बोले, हे ऋषि श्रेष्ठ सुनो, जैसा मैंने सुना है वैसा आपसे कहता हूँ। इस प्रकार विष्णु की प्रार्थना पर ही शिव जी प्रसन्न हुए और पवित्र सहस्त्र नाम को श्रवण कराते हैं। शिवो हरि मृडो रुद्र पुष्कर पुष्प लोचन आर्थी गम्य सदाचार सर्व शंभु महेश्वर शंभु महेश्वर चंद्रापीड चंद्रापीड चंद्र मौली विश्वम विशंभरेश्वर वेदांत सार संदोह कपाली नील लोहिता ध्यानाधरो परिच्छेदो गौरी भर्ता गणेश्वर अष्टमूर्ति विश्वमूर्ति स्त्री वर्ग स्वर्ग साधना ज्ञान गम्यो देव देव श्रित लोचना वामदेवो महादेवो पटु परिबृहो दृढ़ विश्वरूपो विरूपाक्षो बागीश सुरसत्तम सर्व प्रमाण संवादी वृषंको वृषवाहन ईश पिनाकी खड्डवांगी चित्रवेश वेश चिरंतना तमोहारी महायोगी गोप्ता ब्रह्मा च धुर्जटे काल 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 कृतिवास सुभग प्रण वात्समक नग्र पुरुषो जुष्यो दुर्वासा पुर शासन दिव्य युधा स्कंद गुरु परमेष्टि परात् पर अनादि मध्य निधि निधनो गिरीशो गिरिजा धावन कुबेर बंधु श्रीकंठो लोकवर्णोत्तमो मृदु समाधि वेद कोदंडी नीलकंठ पर स्वधि विशालाक्षो मृग व्याघ्र सुरेश सूर्य तापना धर्म तापना क्षमा क्षेत्रम भगवान भग नेत्र भीता। उग्र पशुपति पति अस्ताराक्षर्य प्रिय भक्त परंतप दाता दया करो दक्ष कवर्दी काम शासन शमशान निलय सूक्ष्म शमशान नस्थो महेश्वर रोगकर्ता मृगपति महाकर्ता महाऔषधि पुत्रो गोप्ति गोप्ता ज्ञान गम्य पुरातन नीति सुनीति शुद्धात्मा सोम सोमरत सुखी सोम सोमपो सौम्यो महातेजा महाभूति तेजोमय मृत्योन्मयच्च सुधापति अजात शत्रु अजातशत्रुरालोक संभाव्यो भव्य भावना लोका करो वेद कर सूत्रकार सनातन महर्षि कपिलाचार्य विश्वदीप्ति स्त्री लोचना पिनाक पानी पूर्वदेव स्वस्थित सुकीर्त सुधि धात्रीधामा धाम कर स्वर्ग सर्वगोचर ब्रह्मा श्री सुकर सर्ग कर्णिकारा प्रिय कवि साखो पिसाखो गोसाख शिवो भिषग्नुत्तम गंगा पलो बोध को भव्य पुष्कल अस्थपति स्थिर विजितात्मा विधेयात्मा भूत वाहन सारथी। सग्नोगणकाश्च सुकृतिनिश्च सुकृति संचय। कामदेव कामपालो भस्मोद्धूलित विग्रह भस्म प्रियो भस्मसायी कामी कांता कृतागम समावर्तो निवृत्तात्मा धर्मपुंज सदाशिव अकल्पश्च पुण्यात्मा चतुर्बहुर्दुरासद दुर्लभो दुर्गमो दुर्ग सर्वायुध विशारद अध्यात्म योग निलय निलय अस्तंतु वर्धना शुभांगो लोक सारंगो जगदीशो जनार्दन भस्म शुद्धि करो वीरु रोजस्वी शुद्ध विग्रह असाध्य साधु साध्य च भृत्य मर्कट रूप घृक हिरण्य रेता पौराणो रिपु बहरो बलि महाहर्दो महागर्त सिद्धो वृंदार वंदित व्याघ्र चर्मांबरो व्याली महाभूतो महानिधि अमृतासो मृतवासो पंचजन्य प्रभंजन पंचविंशति तत्व परिजात परावर सुलभ सुवर्त सुरो ब्रह्म वेद निधि निर्धित वर्णा श्रम गुरु गुरु वर्णि शत्रु जिस्त्र शत्रु तापन आश्रम सपन छामो ज्ञान बाण चलेश्वर प्रमाण भूतो दुर्जय सुवर्णो वायुवाहन धनुधरो धनुवेदो गुण शशि गुणाकर सत्य सत्य परो दिनो धर्मो धर्मोंग धर्म साधना अनंत दृष्टि रानंदो दंडो दमेत्यादम अभिचार्यो महामायो विश्वकर्म विशारद वित्तरागो विनीतात्मा तपस्वी भूत भावना उन्मत्त वेश प्रच्छन्नो जीत कामी जितेन्द्रिय महातापा दीर्घतापा अस्थविष्ठ अस्थाविरोधुव ध्रुव अहम संबंत सरो व्याप्ति परमानम परम तप संबंत सर करो मंत्र पर्यत्य सर्वतापन अज सर्वेश्वर सिद्धु महातेजा महाबला योगी योग्यो महारेता सिद्धि सर्वाधिग्र वसुवर सुहना सत्य सर्व पाप हरो हरा सुकृता शोभना अति गवि वेदांगो वेद बिन्मुनि ब्राजिष्णु भोजनम भोक्ता लोकनाथो दुराधर अमृत शाश्वत शांतो वान हस्त प्रतापवान कमंडलु धरो धनवी हवाड़ मन सगोचर अतीन्द्रियो महामाया सर्ववासु श्रुतिपत काल योगी महानादो महात्साहो महाबला महाबुद्धि महावीरिया भूतचारी पुरंदर निशाचर प्रेतचारी महाशक्ति महाभूति अनिदेश्य बपु श्रीमान सर्वचर्यो चर्यो मनोगति बहु श्रुति महामायो नियतात्मा ध्रुवो ध्रुव तेजो तेजो तेज तेजो धूतिधरो जनक सर्वशासन नित्य प्रियो नित्य नित्य प्रकाशात्मा प्रकाशक स्पष्ट क्षरो बुद्धि मंत्र समान सार सपल्लव युगादि क्रीधु गावर्तो गंभीरो वृषवाहन इष्टो विशिष्ट शिष्टेट सुलभ सार शोधना तीर्थ रूप अस्तीर्थ नामा तीर्थ दृश्य अस्तु तीर्थदा वीर चूड़ामणि वेत्ता चिदानंदो नंदेश्वर। आज्ञाधर स्त्रीशूली च विष्टः शिवालया वालखिल्यो महावीरा तिग्मांशु सुवीरधीर खग अभिराम सुशरण सुब्रह्मण्य सुधापति मगधा कोस्को गोवन गोमाविंदरामा सर्वसाधना ललाटक्षो विश्वदेहा सारा संसार चक्र भृत अमोध दंडो मध्यस्थो हरिणो ब्रह्मा वर्चन परमार्थ परमाया सच्यो व्याघ्र कोमला रुचि बहुरुचि वैदो बासपति रहस्पति रवि विलोचना स्कंद शास्ता व्यवस्थो याम युक्ति रुन्नत कृतिश्च सानुराग पुरंजन कैलासाधिपति कांत सवितार विलोचना विश्वतमो वीतमयो विश्वभर्ता निवारित नित्यो नियत कल्याण पुण्य श्रवण कीर्तन दुःस्रवो विश्व सहो दुःस्वप्न नाशना उतारनो दुष्टकृतिहा विज्ञेयो दुःसहो भव अनादि भूर्भो लक्ष्मी किरीट त्रिदशाधिप विश्वगोप्ता विश्वकर्ता सुवीरो रुचिरांगदा जन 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 मादि प्रीति मान्यति मान ध्रुव वशिष्ठ कश्यपो भानु भीर्मो भीम पराक्रम प्रणव सत्य पथा सत्यपथाचारो महाकेशो महाधना जन्मदीपो महादेव सकलागम पारग तत्त्वं तत्व विदेशकात्मा विभु विष्णु विभूषण ऋषि ब्रह्मण ऐश्वर्य जन्म मृत्यु जराधिक पंचतत्व समुत्पत्ति विश्व सेवो विमलोदया अनाधंतो आत्म योनि वत्सलो भूतलोकाखिरिक गायत्री बल्लभ पांशु विश्ववास प्रभाकर शिशु गिरिरत सम्राट सुसेन सुर शत्रुहा अनेमिरिष्टो ने मिच्छी मुकुंदो विगत ज्वर स्वयं ज्योतिर्महाज्योति तजो ज्योतिर चंचला पिंगल कपिलस्य मश्रु भरला नेत्रस्य जीतनु ज्ञान कंधो महानीति विश्वो दीप्ति दीप्ति रूपल्लव भगो विश्व स्वान दित्यो योग पारो बृहस्पति कल्याण गुणनामा च पापः पुण्य दर्शन उदार कृति कृति रूधोगी सुधोगी सद सन्मना नक्षत्रमाली नाकेश स्वाधिष्ठान सदाश्रय पवित्र पापनाश्च मणि मणि पुरोन भोक्ति हिरण्य पुंडरी कमासीना शक्र शांति विरसा कपि उष्णो गिरिपति कृष्ण समर्थो नर्थनाशन अधर्म शत्रु रज्ञ पुरुहूता पुरुश्रुता ब्रह्मा गर्भो बृहद गर्भो धर्म धेनु धेनु नर्थ नागम जगत जग दुतेसी सुगप्त कुमारा कुशलागम हिरण्यवर्णो ज्योतिष्मा। ज्योतिष्मानन्नाभूत रतो ध्वनि आरोग्यो नमनाध्यक्षो विश्वमित्रो धनेश्वर ब्रह्मज्योति वसुधर्मा महाज्योतिर्नुत्तम महामहो मातरिश्वा नव नभस्वानागहार पुलस्त पुरहो गत्यशयो आत्मभूरि निरुद्धो त्रिज्ञानमूर्ति महायशा लोक वीर गर्निवीर चंद्र सत्य पराक्रम व्यालकल्पो महाकल्प कल्प वृक्ष कलाधर अलंकरी चलो रोचिष्णु विक्रमोन्नता आयु शब्द पति बेगी पल्लवना शिखी सारथी असंतुष्टो तिथि शत्रु परमाथि पादपासना वसु सर्वा कव्य परपत्तो विश्व भोजना जप्यो जरादिश मनो लोहितात्मा तनून पात बृहदस्यो नभो योनि सुप्रतिक अस्त मिश्रहा निधाद अस्तपनो मेघ स्वरक्ष परपुंजय सुखानिल रसनुस्पन्न सुरभि शिशिरात्मक वसंतो माधवो ग्रीष्मो नभंतो बीजवाना अंगिरा गुरु गुरु रात्रेयो विमलो विश्ववान पावन सुमति वृंदाम स्त्री विद्धो बरवाह मनोबुद्धि अहंकार क्षेत्रज्ञ क्षेत्रपालक जमद गिरवीर निधि वीरलालो विश्वगाल्व अधोरो नुत्तरो यज्ञ ज्योनिष्ठ से सापत शैलो गगन कुटुंबो दानवाही रिंद दम रजनी जयक जयक त्रारूढ़ी शल्यो लोककल्प विकृत चतुर्वेदश्च श्रुति भर्वाश्च वर्णाश्रम प्रिय आग्रायोथ समामार्य तीर्थदेव शिवालय बहुरूपो महारूप सर्वरूप चराचर न्याय निर्माण यको न्याय न्याय गम्यो निरंतर सहस्त्र मूर्धो देवेंद्र सर्वशास्त्र प्रभंजना मुंडो विरूपो विरिकोटो दंडी दांतो गुणोत्तम पिंगलाक्षो जनाध्यक्षो नीलगिरीवो निरामय सहस्त्रबाहु सर्वे शरण्य सर्वलोकगिरिक पद्मासना परम ज्योति परंपरा परम फलम परगर्भो महागर्भो विश्वगर्भो विक्षणाम क्षणा चराचर योग्यो वरदो वसे सस्तु महाबला देवसूर गुरुदेवो देवासुर महासर देवासुर मम्पा मित्रो देवासुर महेश्वर देवासुरो दिव्यो देवासुर महासर देवादेवो नयो चिंतयो देवात्मा तम संभव सदो महासुर व्याधो देवासिंहो दिवाकर विबुधाग्रावर श्रेष्ठ सर्वदेवोत्तमोत्तम सर्व ज्ञानरत श्रीमा रखी। श्री पार्वती प्रिय वज्रहस्ता सिद्ध खड़गो नरसिंह नरसिंह निपातन ब्रह्मचारी लोकचारी धर्मचारी धनाधिप नंदी नंदेश्वरो नंदो नंदो नग्र वृत्तिचर। सूची लिंगाध्यक्ष सुराध्यक्षो युगाध्यक्षो युगापह स्वधर्मा स्वगर्ता स्वर्गी स्वर स्वरमय स्ववन वानाध्यक्षो बीजकर्ता धर्मकृत किधर मर्म संभव दंभो लोभो तथैव शंभु सर्वभूत महेश्वर शमशान निलय त्यक्ष सेतुर प्रतिमा कृति लोकोत्तर स्फुटो लोक त्र्यंबको नागभूषण अंधकारी अंधकारी मर्य दोषी विषकंध कंधर पातन हीन दोषो छह गुणों दक्षारी पूष दंत भीष्टा पूर्ण पुर्यता पुण्य सुकुमार सुलोचना सन्मार्ग प्रियो धूर्तो पुण्य कृति कृतिनामया मनोज वस तीर्थो करो जटिलो नियमेश्वर जीवांतो करो जीवांत करो नित्यो वासुरेता वसुप्रदा सदगति सिद्धिता सिद्धि सजाति खलकंटक कलाधरो महाकालो भूत सत्य परायणा लोक लावण्य कर्ता च लोकोत्तर सुखालया चंद्र संजीवन शास्ता लोक ग्राहो महादीप लोक बंधु लोकनाथ कृत्य कृति भूषिता अनुपायोक्षर कांत सर्वशास्त्र भृतांबर तेजोमय धूतिधरो लोकमानी घृणाद व सूचि स्मिता प्रसन्नात्मा हाज्यो दूर्तिकर्म ज्योतिर्मयो जगन्नाथो निराकरो जलेश्वर तुम्बीनो महाकायो विशोक शोकनाशक त्रिलोकप त्रिलोकेश सर्वशुद्धिर शुद्धिदोक्ष दोक्षद अव्यक्त लक्षणो देवो व्यक्तो व्यक्तो विशांतपति वरशिलो वसुर्णा वसुर्णा सासरो मानधरो भय ब्रह्मा विष्णु प्रजापाली पालो हसो हंस गति वर्य मेघा विधाता धाता च स्पर्शा हर्ता हर्ता चतुर्मुखा कैलाश शिखरावासी सर्वावासी सदाशगति हिरण्यगर्भो द्रुहिनो भूतपालकोथ भूपति सदा सदा योगी योग वियोगी वरदो ब्रह्मान प्रिय देव प्रिय देवनाथो देव को देव चिंतक विश्वमाक्षो विरूपाक्षो वृषुदो वृषभ वर्धन निर्ममो निरहंकारो निर्मोहो निरुपद्रव सर्पः दर्पदो दीप्त सर्व सर्वर्तु परिवर्तक सहस्राक्षी भूर्तिभूष अस्तिंधाकृति किचि दक्षिणा भूत भव्य भवानाथो विभो भूति नाशना अर्थो अर्थो अनर्थो महाकोश फरकाय कपल कपंडित निष्कंटक पितानंदो निव्यर्धो निव्यर्जो अकंपितो गुणग्राही नैकात्मा नैक कर्म प्रीता सुप्रीत सुखद सूक्ष्म शुक्रो दक्षिणा नीला नंदी स्कंदो धरो धुर्य प्रकट प्रीतिवर्धन अपराजिता सर्वमाहो गोविंद सत्यवाहना वाहना अभिहित स्वभिहित सिद्धो प्रीत मूर्ति मूर्ति तिर शोधना वरा श्रृंग भृग श्रृंगी बलवन नायक श्रुति प्रकाशना श्रुति माने कब कबंधु नेक धृका। श्रीवत्सल शिवारंभ शांत व्रत समोयस दृश्यो भृश्यो भूर्ति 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 कृत भावना अकंपो भक्ति कायस्तु कालहानि कला विभु सत्यव्रती महात्यागी नित्य शांति परायण परार्थ वृत्तो वर्धो विकट अस्तु विशारद सुभद शुभकर्ता च शुभ नामा शुभ स्वयं स्वयं अनार्थिदो गुणग्राही हा कर्ता कनक प्रभ स्वभाव भद्रो मध्यस्थ शीघ्रोगो शीघ्रनाशन शिखंडी कवची शूली जटी मुंडी च कुंडली अमृत्यु सर्वदृक सिंह तेजो राशि महामानी असंख्यो म्यात्मा वीरवान तीर्थ कोविद वैद श्रवा वियोगात्मा परावर मुनीश्वर अनुत्तमो दुराधर्षो मधुर प्रिय दर्शन सुरेश स्मरण सर्वशाब्द प्रतपतां प्रशांत बुद्धि बुधिर सूक्ष्म संग्रहो नित्य सुंदरा वैघाग्र छत्रीस साकल्य सर्वरीपति परमार्थ गुरु गुरुदत्त शरीरारस्थित वत्सल सोमो रसव्यो रसद सर्वसत्वावलंबना। यहाँ तक कि सहस्त्र अर्थात 1000 नाम पूर्ण हुआ। और जब इस प्रकार भगवान विष्णु ने शिव जी की स्तुति की तथा जो वे कमलों से उनकी पूजा कर रहे थे, पूजन कर ही उन्होंने उसकी प्रार्थना की, तो हे तुझे उस समय लीलाधारी शिव जी ने जो लीला की उस अद्भुत चरित्र को सदा सादर सुनो। इस अध्याय के श्रवण हेतु आपका हृदय से धन्यवाद। हम आशा करते हैं कि शिव महापुराण की यह दिव्य कथा आपको आध्यात्मिक शांति और गहन ज्ञान प्रदान कर रही होगी। कृपया अगले अध्याय के लिए हमारे साथ जुड़े रहें और अपने सुझाव एवं भावनाएं कमेंट के माध्यम से अवश्य साझा करें। धर्म, भक्ति और ज्ञान की इस पावन यात्रा में आपका साथ हमारे लिए अत्यंत मूल्यवान है। ओम नमः शिवाय। यदि यह प्रस्तुति आपको पसंद आई हो, लाइक करें, कमेंट करें, सब्सक्राइब जरूर करें। बेल आइकॉन दबाना ना भूलें ताकि अगला अध्याय आपसे छूटे नहीं, और इस पावन ज्ञान को ही शेयर करें अपने परिवार और मित्रों तक।